द्वितीयस्कन्धः अथ नवमोऽध्यायः। 9th chapter, second skanda, 9th chapter. श्रीशुक उवाच आत्ममायामृते राजन् परस्यानुभवात्मनः न कथेतार्थसम्बन्धः स्वप्नदष्टुरिवाञ्जसा बहुरूपैव भाति बाह्या बहुरूपया रममाणो गुणेश्वस्य गावमाहम् इति मन्यते यर्हि वाहमहिन्निस्वे परस्मिन् कालमाययोः रमेत गतसम्मोहक त्यक्तोदास्ते ततो भयम् आत्मतत्त्वविशुद्ध्यर्थं यदाह भगवानिदं ब्रह्मणे दर्शयन् रूपम् अव्यलीकव्रतादः स आदिदेवो जगतां परो गुरुः स्वदित्यमास्ताय सुदुक्षैक्षत तां नादिगच्छद्दृशमत्र सम्मतां प्रपञ्चनिर्माणविदर्यया भवेत् स चिन्तयन् द्वयक्षरमेकदाम्बसी उपाशिनोद्विर्गतिदं वचो विभुः स्पर्शेषु षोडशमेकविंशम् निष्किञ्चनानां नृपयद्धनं विदुः दिशव्यतद्वक्तृक्षया दिशो विलोक्य तन्त्राण्यद पश्यमानः स्वदित्यमास्ताय विमृश्यदद्धितं तपस्युपादिष्टैवाददे मनः दद्यं सहस्राब्दममोघदर्शनो यदानिलात्वा विजितो वयेन्द्रियः अगत्यतस्माखिललोकतापनं तपस्तपीयान्तपतां समाहितः तस्मै स्वलोकं भगवान् सबाधितः सन्दर्शयामास परं तयत्परम् व्यपेत संक्लेश विमोह साध्वसं स्वदिष्टवद्भिः विबुधैरभिष्कृतम् प्रवर्तते यत्र रजस्तमस्तयोः सत्त्वं च मिश्रं न च कालविक्रमः न यत्र माया किमुता परे हरेः अनुवर्ता यत्र सुरासुरार्चिताः श्यामावदाताच्युतपत्रलोचनाः शङ्गवस्त्राः सुपेशवः सर्वे चतुर्बाहव उन्मिषन्मनिः प्रवेकनिष्काभरणा सुवर्चसः प्रवालवैदूर्यमृणालवर्चसः परिस्फुरत्कुण्डलमौलिना मौलिमालिनः राजश्चुदर्यः परितो विराजिते रसत्रिनानावलिभिर्महात्मनां विद्योतमान प्रमदोतमादिभिः सविद्युत् अभ्रावलिभिर्यता नमः श्रीर्यत्र रूपिणी उरुगाय पादयोः करोति मानं बहुधा विभूतिभिः प्रेङ्कंशिताया कुसुमाकरानुगैः विकीयमाना प्रियकर्म गायति तदर्श तत्राखिल सत्पदामदिः श्रियः पतिं यज्ञपतिं जगत्पतिं सुनन्दनन्न प्रबलाहनादिभिः सुपार्षदमुख्यैः परिसेवितं विपुं प्रसादाभिमुखं दृगासवं प्रसन्नहासारुणलोचनाननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षसि लक्षितं श्रिया अध्यर्हणीयासनमास्तितं परं मृतं चतुष्षोडश पञ्चशक्तिभिः युक्तं भगैस्वरि इतरत्र जाद्रुवैः स्वयेव धामन् भ्रममाननीश्वरं तद्दर्शनाह्लाद परिप्लुतान्तरो दृश्यत्तनुः प्रेमवराट् सुलोचनः नाम पादाम्बुजमस्य विश्वसृग यत्पारमहंस्येन पठादिगम्यते तं प्रीयमानं समुपस्थितं तदा प्रजाविसर्गे निजशासनार्हणं बभाषयीशस्मितशोषिता गिरा प्रियं प्रीतमनाकरे स्पृशन् श्रीभगवानुवाच त्वयाहं तोषितः सम्यक् वेदगर्भसदृक्षया चिरं भृतेन तपसा दुस्तोषकूटयोगिना वरं वरय भद्रं ते वरेशं माभिवाञ्छितं ब्रह्मन् श्रेयः परिश्रामः पुंसो मद्दर्शनावधिः मनीषितानुभावोऽयं मम लोकावलोकनं यद् उपश्रुत्य रहसि च कर्त परमं तपः प्रत्याविष्टं मया तत्र त्वयि कर्म विमोहिते तपो मे हृदयं साक्षात् आत्माहं तपसो नग सृजामि तपसैवेदं गसामि तपसा पुनः विभर्मि तपसा विश्वं वीर्यं मे दुच्चरं तपः ब्रह्म उवाच भगवन् सर्वभूतानामध्यक्षोऽवस्थितो गुहां वेद हि अप्रतिरुद्धेन प्रत्यानेन चिकीर्षितम् तथापि नाथमानस्य नाथानाथयनातीतं परावरेधा रूपे जानीयान्ते तु अरूपिणः तथा आत्ममायायोगेन नानाशक्ति उपबृंहितं विलुम्पन् विसृजन् गृह्णन् बिभ्रदात्मानमात्मना क्रीडस्यामोघसङ्कल्प उन्ननाभिः यतोर्नुते तथा तद्विषयान् देहि मनीषा मयि माधव भगवत्शिक्षितमहं करवाणीः अतन्त्रितः लेखमानः प्रजासर्गं मध्येऽयं यदनुग्रहात् यावत् सखा सख्युरिवेशते कृतः प्रजाविसर्गे विभजामि भोजनं
अविद्यवस्थे परिकर्मणि स्थितो मामे समुन्नद्धमदो जमानिनः श्रीभगवानुवाच ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं सरहस्यं तदङ्गं च गृहानगदितं मया यावानहं नता भावो यद्रूपगुणकर्मकः तथैव तत्त्वविज्ञानम् अस्तु ते मदनुग्रहात् अहमेवासमेवाग्रे नान्यद्यत् सदसत्परम् पश्चादहं यदेतच्च योगशिष्येत सोऽप्यहम् तीर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद्विद्यात् आत्मनो माया यथा भासो यथा तमः यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टानि अप्रविष्टानि तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यस्यात् सर्वत्र सर्वदा एतन्मतत्समादिष्ट परमेण समाधिना भवान् कल्पविकल्पेषु न विमुच्यति कर्हिचित् श्रीशुक उवाच सम्प्रदिश्यैव मजनो जनाना परमेष्टिनम् पश्यतः तस्य तद्रूपम् आत्मनोऽन्यरुणद्धरिः अन्तर्हितेन्द्रियार्थाय हरये विहिताञ्जलिः सर्वभूतमयो विश्वं सुसज्जेदं सपूर्ववत् प्रजापतिर्धर्मपतिः एकदा नियमान्यमान् भद्रं प्रजानामन्विच्छन् आदिष्टत्वर्तकां यया तं नारदः प्रियतमो वित्तादानाम् अनुव्रतः शुश्रूषमाणशीलेन प्रश्रयेण दमेन च मायां विविदिशन् विष्णोः माये तस्य महामुनिः महाभागवतो राजन् पितरं पर्यतोषयत् तुष्टं निशामि पितरं लोकानां प्रपितामहं देवर्षिः परिपप्रच्छ भवान् यन्नानुपृच्छति तस्माइदं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राह प्रीतः पुत्राय भूतकृत् नारद प्रागमुनये सरस्वत्याः तटे नृप ध्यायते ब्रह्म परमं व्यासायामित तेजसे यतुताहं त्वया पृष्टः वैराजात् पुरुषादिदं यथासीत् तत् उपाख्यास्ये प्रश्नान् अन्यांश्च कृत्स्नशः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे नवमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय। श्री व्यास भगवान की जय।